संस्कृत शास्त्र में हार्दगत है। पूर्व में हमने अपेक्षा शब्द का अभ्यास किया है। आइए अब फिर इस शब्द का अभ्यास करें और आगे जानवरों के नाम के बारे में जानकारी प्राप्त करें। नमो नमः। संस्कृत भाषा शिक्षणे भवतां हार्दं स्वागतम्। सज्जाः भवन्तु। संस्कृत संभाषणस्य अभ्यासं कुर्मः। वयं पूर्वतनपाठे अपेक्षया इति अंशं ज्ञातवन्तः। इदानीम् अस्मिन् विषये एव पुनः किञ्चित् अभ्यासं कुर्मः। यथा भीमः दुर्योधनस्य अपेक्षया बलवान्, रावणस्य अपेक्षया रामः पराक्रमी, बकासुरस्य अपेक्षया अधिकं कोऽपि न खादति। अपेक्षया अर्थं ज्ञातवन्तः वा? एतान् शब्दान् उपयुज्य अपेक्षया इति योजयित्वा वाक्यं वदामः। यथा रमानन्दस्य अपेक्षया गोपालः बुद्धिमान्। वदन्तु। रमानन्दस्य अपेक्षया गोपालः बुद्धिमान्। राकेशस्य अपेक्षया नवीनः बलवान्। अनितायाः अपेक्षया तेजस्विनी उन्नता। मोहनस्य अपेक्षया सञ्जीवः गुणी। राधाकृष्णस्य अपेक्षया नन्दकुमारः चतुरः। रङ्गराजस्य अपेक्षया राजीवः ज्येष्ठः। राज्ञ्याः अपेक्षया लता सुन्दरी। सीतायाः अपेक्षया मालती सहनशीला। रमेशस्य अपेक्षया प्रमोदः अलसः। प्रशान्तस्य अपेक्षया श्रीरामः वीरः। कावेर्याः अपेक्षया गंगा दीर्घा। पाकिस्तानस्य अपेक्षया भारतं विशालम्। पुनः वदन्तु। पाकिस्तानस्य पुनः अपेक्षया भारतं विशालम्। उत्तमम्। इदानीम् अपेक्षया इति उपयुज्य भवन्तः वाक्यानि वदन्तु। वदन्ति वा? भाग्यश्री आरम्भं करोतु। कर्णः अर्जुनस्य अपेक्षया पराक्रमी। उत्तमम्। बलरामस्य अपेक्षया श्रीकृष्णः चतुरः। उत्तमम्। षण्मुखस्य अपेक्षया गणेशः चतुरः। अर्जुनस्य अपेक्षया एकलव्यः धनुर्विद्यायां निपुणः। मम अपेक्षया मम पुत्री उन्नता। पाश्चात्य संस्कृतेः अपेक्षया अस्माकं भारतीय संस्कृतिः श्रेष्ठा। अमृतस्य अपेक्षया सुभाषितरसः मधुरः। उत्तमम्। सन्ध्यायाः अपेक्षया त्रिवेणी श्रेष्ठा। मम भगिन्याः अपेक्षया अहमेव दीर्घा। सर्वासां भाषाणाम् अपेक्षया संस्कृतभाषा मधुरा। उत्तमम्। मम अपेक्षया एषः कृशः। रामस्य अपेक्षया अहं सुन्दरः। उत्तमम्। अग्रजायाः अपेक्षया अनुजः धीरः। मम अपेक्षया एषः वीरः। उत्तमम्। मम अपेक्षया एषः बुद्धिमान्। तुङ्गानद्याः अपेक्षया
गङ्गानदी श्रेष्ठा। गर्भस्य अपेक्षया हरिणी सुन्दरी। उत्तमम्। शालाशिक्षणस्य अपेक्षया गुरुकुलशिक्षणं श्रेष्ठम्। विद्यार्थिनः अपेक्षया शिक्षकः बुद्धिमान्। उत्तमम्। अहम् इदानीं किमपि श्रावयामि, भवन्तः शृण्वन्तु। गीतं मधुरम् अस्ति खलु? रघुवंशम् उत्तमं काव्यं खलु? कालिदासः श्रेष्ठः कविः खलु? आम्, कालिदासः श्रेष्ठकविः। उत्तमम्। रामायणम् आदिकाव्यं खलु? आम्, रामायणम् आदिकाव्यम्। उत्तमम्। पुष्पं सुन्दरम् अस्ति खलु? खलु इत्यस्य अर्थं ज्ञातवन्तः खलु? भवन्तः खलु योजयित्वा वदन्तु। यथा अद्य शैत्यम् अधिकम् अस्ति। अद्य शैत्यम् अधिकम् अस्ति खलु? एवं वदन्तु। पुनः वदामि, अद्य शैत्यम् अधिकम् अस्ति। भोजनम् उत्तमम् अस्ति। परीक्षा सन्निहिता। परीक्षा सन्निहिता खलु? माता कुशलिनी। पिता वित्तकोशे कार्यं करोति। अनुजः विदेशं गतवान्। इदानीं पुनः एकम् अभ्यासं कुर्मः। अत्र एव गणद्वयं कुर्मः। भवत्यः एकं वाक्यं वदन्तु। भवन्तः खलु योजयित्वा तदेव वाक्यं पुनः उच्चारयन्तु। अनन्तरं भवन्तः एकं वाक्यं वदन्तु। भवत्यः खलु योजयित्वा पुनः उच्चारयन्तु। आरम्भं कुर्मः। सुदर्शनः सज्जनः। सर्वे वदन्तु। उत्तमम्। अश्वः शीघ्रं धावति। अश्वः शीघ्रं धावति खलु? भरतनाट्यं रमणीयम्। खलु? सङ्गणकं बहूपयुक्तम्। सङ्गणकं बहूपयुक्तं खलु? श्रुतिः बुद्धिमती। खलु? विद्यालयस्य परिसरः बहु सुन्दरः। विद्यालयस्य परिसरः बहु सुन्दरः खलु? इदानीं भवन्तः वाक्यानि वदन्तु। खलु इति उपयुज्य वाक्यं रचयन्तु। रामः पराक्रमी खलु? भावचित्रं सम्यक् अस्ति खलु? सन्ध्या बुद्धिमती खलु? सीता दीर्घा खलु? अस्माकं देशः सुन्दरः खलु? उत्तमम्। अरण्यं भयङ्करं खलु? भवती सम्यक् नृत्यं करोति खलु? वाटिका अतीव प्रशान्ता खलु? एतत् कङ्कणं खलु? उत्तमम्। बकासुरः बहु खादति खलु?
संस्कृतगीतं सुश्राव्यं खलु। पाणिनि बुद्धिमान् खलु। उत्तमम्। वृक्षे पत्राणि सन्ति खलु। भीमः बलवान् खलु। संस्कृतभाषा सुन्दरा खलु। सुन्दरी खलु, पुनः वदतु। संस्कृतभाषा सुन्दरी खलु। उष्ट्रः उन्नतः खलु। इदानीं बहु आतपः खलु। उत्तमम्। विमानयानम् आह्लादकरं खलु। इयं संस्कृतकक्षा खलु। आप आएंगे ना? इस तरह का वाक्य बताने में हम भवान आगमिष्यति खलु ऐसे वाक्य का प्रयोग करते हैं। अहो, कुक्कुरः भषति। कुक्कुरः कुक्कुरः भौ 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 इति भषति। कुक्कुरः कथं भषति? कुक्कुरः कुक्कुरः किं करोति? कुक्कुरः गृहस्य रक्षणं करोति। कुक्कुरः गृहस्य रक्षणं करोति। कुक्कुरः वदन्तु। व्याघ्रः व्याघ्रः वने भवति। व्याघ्रः गर्जति। व्याघ्रः गर्जति। व्याघ्रः व्याघ्रः किं करोति? व्याघ्रः मृगं मारयति। व्याघ्रः मृगं मारयति। गजः गजः स्थूलः अस्ति। गजः कथमस्ति? गजः किं करोति? गजः वस्तु नयति। गजः वस्तु नयति। गजः गजः बृंहति। गजः किं करोति? मार्जालः मार्जालः म्याऊ वदति। मार्जालः कथं वदति? मार्जालः मार्जालः वदति। मार्जालः किं पिबति? मार्जालः दुग्धं पिबति। मार्जालः किं करोति? मार्जालः मूषकं खादति। मूषकं खादति। मार्जालः धेनुः धेनुः अम्बा वदति। धेनुः किं ददाति? धेनुः दुग्धं ददाति। किं खादति? भवान् वदतु। धेनुः तृणं खादति। धेनुः तृणं खादति। धेनुः धेनुः वदति। अश्वः अश्वः धावति। अश्वः धावति। अश्वः कथं धावति? अश्वः शीघ्रं धावति। अश्वः हेषते। अश्वः हेषते। अश्वः इदानीं केषाञ्चित् पक्षिणां नाम अपि जानीमः। काकः काकः रटति। काकः रटति। काकः कथं रटति? काकः का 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 इति रटति। शुकः शुकः सुन्दरः अस्ति खलु? शुकः
शुकस्य वर्णः कः? शुकस्य वर्णः हरितः। शुकस्य वर्णः कः? हरितः। हंसः। हंसः जले सञ्चरति। हंसः किं करोति? चटकः। चटकः चिल्लति। चटकः चिल्लति। सिंहः गर्जति। व्याघ्रः गर्जति। गजः बृंहति। वृषभः नर्दति। अश्वः हेषते। मार्जालः वदति। कुक्कुरः भषति। चटकः चिल्लति। काकः रटति। जानवरों के नाम को संस्कृत में कैसे बताना है यह आप जान गए होंगे। काकः रटति कथम्? काका इति किल। काका इति किल। धेनुः वदति कथम्? अम्बा इति किल। अम्बा इति किल। बिडलः वदति कथम्? मियाव् इति किल। मियाव् इति किल। चटकः वदति कथम्? चिउ चिउ इति किल। चिउ चिउ इति किल। कुक्कुरः भषति कथम्? भौ भौ इति किल। भौ भौ इति किल। बेकः करोति कथम्? बा बा इति किल। बा बा इति किल। अजः वदति कथम्? मै इति किल। मै इति किल। सर्पः करोति कथम्? बुस् बुस् इति किल। बुस् बुस् इति किल। पिकः कूजति कथम्? इति किल। इति किल। वयम् इदानीम् एकं सुभाषितं शृणुमः। सुलभाः पुरुषाः लोके सततं प्रियवादिनः अप्रियस्य च पथ्यस्य वक्ता श्रोता च दुर्लभः सुलभाः पुरुषाः लोके सततं प्रियवादिनः अप्रियस्य च पथ्यस्य वक्ता श्रोता च दुर्लभः इदानीं यत् सुभाषितं श्रुतवन्तः तस्य तात्पर्यम् एवमस्ति। लोके प्रियवाक्यानि वक्तुं सर्वेपि उत्सहन्ते एव, तथैव श्रोतुम् अपि बहुजनाः सज्जाः भवन्ति। अप्रियं किन्तु हितकरं तादृशवचनानि केचन एव वदन्ति, तथैव तानि वचनानि श्रोतुं केचन एव उत्सहन्ते। अतः एव लोके अप्रियस्य पथ्यस्य वचनस्य श्रोता वक्ता द्वौ अपि दुर्लभौ। हमेशा प्रिय बोलने वाले पुरुष इस लोक में बहुत हैं, किंतु अप्रिय और ग्राह्य वचन के वक्ता और श्रोता दोनों ही बहुत कम है।
अहम् इदानीम् एकां कथां वदामि। महाराजस्य विक्रमादित्यस्य औदार्यं प्रसिद्धमेव। विक्रमादित्यः परम उदारः प्रजारञ्जकः च आसीत्। सः प्रजानां कष्टपरिहारार्थं सर्वत्र सदा सञ्चारं करोति स्म। एकदा अश्वारोही विक्रमादित्यः अरण्यमार्गे एकाकी एव गच्छन् आसीत्। सन्ध्याकालः सन्निहितः इति शीघ्रं वनात् बहिः गच्छामि इति चिन्तयन् आसीत्। तावता एव दूरे कस्याश्चित् गोः आक्रन्दनं श्रुतम्। तां दिशाम् अनुसृत्य एव विक्रमादित्यः तत्र गतवान्। तदा वर्षाकालः आसीत्, अतः नदीषु प्रवाहः आसीत्। भूमिः सर्वथा पङ्किला आसीत्। सर्वे गर्ताः अपि जलेन पूर्णाः आसन्। एतादृशे कस्मिंश्चित् मलिनगर्ते काचित् गौः पतित्वा आक्रन्दति स्म। एतद् दृष्ट्वा महाराजः गोः रक्षणार्थं स्वयमेव पङ्कम् अवतीर्णवान्। किन्तु सोऽपि पङ्के निमग्नः इव अभवत्। रात्रिः इत्यतः एकाकी एव धेनुं रक्षितुं सः न शक्तवान्। धेनुः अपि प्राणभीत्या उच्चैः आक्रन्दति स्म। तत् श्रुत्वा कश्चन सिंहः तत्र आगतः। सः गां खादितुम् इष्टवान् च। तदा तत्र विद्यमानः अश्वः सिंहं दृष्ट्वा पलायनं कृतवान्। इदानीम् एकाकी महाराजः गां रक्षितुम् इच्छति, किन्तु सिंहः गां खादितुम् इच्छति। अतः महाराजः सिंहस्य भयजननार्थं स्वस्य कोशात् खड्गं स्वीकृतवान्। यदा यदा सिंहः गां खादितुम् आगच्छति, तदा तदा एषः महाराजः खड्गं दर्शयन् तं सिंहं भाययति स्म। गर्तस्य समीपे एकः वटवृक्षः आसीत्। तत्र स्थितः कश्चन शुकः एतत् सर्वं पश्यन् आसीत्। सः महाराजम् उक्तवान्, भोः राजन्, अस्याः गोः मरणं सन्निहितम् अस्ति। भवान् एतां सिंहात् रक्षति चेदपि किमपि प्रयोजनं नास्ति। यतः पङ्के पतिता धेनुः प्रातःकालात् पूर्वमेव निमज्जति। वृथा भवतः प्राणत्यागं करोति। अतः भवान् व्यर्थं कार्यं त्यजतु। इदानीं सिंहः एकः एव अस्ति। घण्टाभ्यन्तरे सिंही अपि अत्र आगच्छति। किञ्चित् कालानन्तरम् अन्ये क्रूरजन्तवः अपि आगच्छन्ति। अतः व्यर्थकार्यं परित्यजतु। भवतः प्राणरक्षणार्थम् अस्य वृक्षस्य उपरि उपविशतु इति। शुकस्य वचनं श्रुत्वा महाराजः उक्तवान्, भो शुक, मद्विषये तव प्रीतिं ज्ञात्वा सन्तुष्टः अहम्। किन्तु अनीतिमार्गं भवान् न उपदिशतु। यतः स्वस्य प्राणरक्षणार्थं कृमिकीटादयः अपि यतन्ते, किन्तु यः अन्येषां प्राणरक्षणार्थं जीवति सः एव धन्यः। मम प्रयत्नेन लाभः भवति वा न वा अहं न जानामि, किन्तु गोः रक्षणं मम कर्तव्यं। मम प्राणान् पणीकृत्य वा अहम् एतां धेनुं रक्षामि एव इति उक्तवान्। ततः राजा प्रातःकालपर्यन्तमपि गोः रक्षणं कृतवान्। प्रातःकाले
सिंहरूपेण स्थितः देवेन्द्रः स्वस्य रूपं प्राकटयत्। गोरूपेण स्थिता भूदेवी, शुकरूपेण स्थितः धर्मः चापि स्वस्वरूपं प्रकटितवन्तौ। ते सर्वेपि विक्रमस्य त्यागं शौर्यं च श्लाघित्वा तम् अभिनन्दितवन्तः। एवं विक्रमस्य औदार्यं लोकोत्तरमासीत्। कथायाः अर्थं ज्ञातवन्तः किल? धन्यवादः। नमो नमः।